प्रध्वंसिनीं कालिकां काञ्चीनूपुरहारदामसुभगां काञ्चीपुरीरायिकां कामाक्षीं करिकुम्भसन्निभकुचां वन्दे महेशप्रियाम्। काशाभां शुकभासुरां प्रविलसद्घोषातकी सन्निभां चन्द्रार्कानलोचनां सुरुचिरालङ्कारभूषोज्ज्वलां ब्रह्मश्रीपतिवासवारिमुनिभिः संसेविताङ्घ्रिद्वयां कामाक्षीं गजराजमन्दगमनां वन्दे महेशप्रियाम्। ऐं क्लीं सौरितियां वदन्ति मुनयस्तत्त्वार्थरूपां परां वाचामादिमकारणं हृदि सदा ध्यायन्ति यां योगिनः बालां फालविलोचनां नवजपार्णां सुषुम्नाश्रितां कामाक्षीं करितावतं ससुभगां वन्दे महेशप्रियाम्। यत्पादाम्बुजरेणुलेशमनिशं लब्ध्वा विधत्ते विधिर्विश्वं तत्परिपाति विष्णुरखिलं यस्याः प्रसादाच्चिरम् रुद्रः संहरति क्षणात् तदखिलं यन्मायया मोहितः कामाक्षीम् अतिचित्रचारुचरितां वन्दे महेशप्रियाम्। सूक्ष्मात् सूक्ष्मतरां सुलक्षिततनुं शान्ताक्षरैर्लक्षितां दीक्षाशिक्षितराक्षसां त्रिभुवनक्षेमङ्करीमक्षयां साक्षाल्लक्षणलक्षिताक्षरमयीं दाक्षायणीं साक्षिणीं कामाक्षीं शुभलक्षणैः सुललितां वन्दे महेशप्रियाम्।
सुभगा कल्याणी कलितावतार सुभगा कस्तूरिका चर्चिता कंपातीररसालमूलनिलया कारुण्यकल्लोलिनी कल्याणानि करोतु मे भगवती काञ्चीपुरी देवता कल्याणानि करोतु मे भगवती काञ्चीपुरी देवता काञ्चीपुरी देवता काञ्चीपुरी देवता इति श्रीमदादिशङ्कराचार्य विरचितम् श्री